मौनव्याघ्रा प्रकटित परब्रह्मतत्त्वं युवानम् वर्षिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलित चिन्मुद्रमानन्दमूर्तिं स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरण दुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धाः शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्याना शिष्यास्तु उच्छिन्नसंशयाः निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। चिद्घनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। इति श्रीदक्षिणामूर्तिस्तोत्रम् सम्पूर्णम्। श्री दक्षिणामूर्त्याष्टकम्। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्यपि महा योगीव यत् स्वेच्छया
तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्धगं भासते साक्षात् तत्त्वमसीति वेदवचसायो बोधयत्याश्रितान् यत्साक्षात्करणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये नानाचित्रघटोदरस्थितमहा दीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्ये तत्समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडो पमास्त्वहमिति भ्रान्ता वृषं वादिनः मायासिक्तिविलासकल्पितमहा व्यामोहसंहारिणे तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये राहुग्रस्तदिवाकरेन्द्रसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजता यो मुद्रया भद्रया तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामिः सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः
स्वप्ने जाग्रति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये। भूरम्भांस्य नलो नीलोम्बरमहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्याष्टकम् नान्यत् किञ्चन विद्यते विमृश्यता यस्मात् परस्माद्विभोः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनास्य श्रवणाददर्थ मननाध्यानाच्च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् इति श्रीदक्षिणामूर्त्याष्टकं सम्पूर्णम्। ऋषय ऊचुः कथं संकल्पसिद्धिः स्यात् वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तो ऋषयः सर्वे शीघ्रं संकल्पसाधनम् सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितम् दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरम् मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नसः तन्त्रजालान्यनेकानि मया तत्त्वश्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युद्दीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारोह्य गम्यते इत्युक्त्वा वृषमारोह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन् क्वचिद्विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं
नखदं श्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकाय समायुतम् अप्रयत्नमनाय समखिन्नं सुखमास्थितम् पलायं तं मृगं पश्चाद्व्याघ्रो भीत्या पलायितः एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम् श्रीपार्वत्युवाच किमाश्चर्यम् अग्रे शम्भो निरीक्ष्यताम् इत्युक्तः सततः शम्भो दृष्ट्या प्राह पुराणवित् श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाङ्मानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित् मया सम्यक् समासेन वक्ष्यते शृणु पार्वती अयं दूरश्रवा नाम भिल्लः परमधार्मिकः समित्कुशप्रसूनानि कन्दमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत् सिद्धं दत्तात्रेयं दिगम्बरम् दत्तात्रेयस्मतृगामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयसमुत्थितः तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे निषेदं तं दत्तात्रेयमुवाच तम् मयोपहूतः सम्प्राप्तो दत्तात्रेयमहामुने स्मतृगामी त्वमित्येतत् किं वदन्तीं परीक्षितुम् मयाद्य संस्मृतोऽसि त्वमपराधं क्षमस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरेतृषी अभक्त्या वा सुभक्त्या वा यस्मरेन्नामनन्यधेः तदानीं तमुपागम्य ददामि तदभीप्सितम् दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम् युधिष्ठं तत्वृणीष्वत्वं यत्प्राप्तोऽहं त्वया स्मृतः दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते क्वचित्ते यत् स्थितं तन्मे प्रयच्छ मुनिपुङ्गव श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाणेत्यवदन्मुनिं तथेत्यङ्गीकृतवते दलादमुनये मुनिः स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्ठुप् छन्दः श्रीदत्तात्रेयो देवता द्राम्बी
शक्तिः क्रौं कीलकम् ॐ आत्मने नमः ॐ द्रीं मनसे नमः ॐ आं द्रीं श्रीं सौः ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः ॐ द्रामङ्गुष्ठाभ्यां नमः ॐ द्रीं तज्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्र करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं शिखायै वषट् ॐ द्रैं कवचाय हुं ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रः अस्त्राय फट् ॐ भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्राचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः वाराणसीपुरस्नायी कोल्हापुरजपादरः महुरीपुरभीक्षासी सह्यसायी दिगम्बरः वैडूर्यसदृशस्फूर्तिश्चलत् किञ्चिज्जटाधरः स्निग्धधावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिकः भ्रूवक्षश्मश्रुनीलाङ्कः शशाङ्कः शत्रुशाननः हासनिश्चितनीहारः कण्ठनिश्चितकम्बुकः मांसलांसो दीर्घबाहुः पाणिनिश्चितपल्लवः विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः पृथुलश्रोणिललितो विशालजघनस्थलः रम्भास्तम्भोपमानोरुजानुपूर्वैकजङ्घकः गूढगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविन्दसदृशरमणीयपदाधरः चर्माम्बरधरो योगी स्मतृगामी क्षणे क्षणे ज्ञानोपदेशनिरतो विपद्धरणदीक्षितः सिद्धासनसमासीन ऋजुकायो हसन्मुखः वामहस्तेन वरदो दक्षिणेनाभयङ्करः बालोन्मत्तपिशाचेभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगः सर्वकामदः भस्मोद्धूलितसर्वाङ्गो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः एवं ध्यात्वानन्यचित्तो मद्वज्रकवचं पठेत् मामेव पश्यन् सर्वत्र समयासः सञ्चरेत् दिगम्बरं भस्मसुगन्धलेपनं चक्र
चक्रं त्रिशूलं डमरुं गदायुधं पद्मासनं योगिमुनीन्द्रवन्दितं दत्तेति नामस्मरणेन नित्यम्। अथ वज्रकवचं दत्तात्रेयशिरः पातु सहस्राब्जेषु संस्थितः भालं पात्वानसूयेयश्चन्द्रमण्डलमध्यगः कोचं मनोमयः पातु हंसं द्विदलपद्मभोः ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकश्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशाराब्जस्थितस्त्वात्मावताद्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृतादिभुः चतुर्णी शत्रुजित् पातु पातु वक्षस्थलं हरिः कादिठान्तद्वादशार पद्मगो मरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञ कुक्षिं पातु कृपानिधिः डकारादिफकारान्तदशारसरसीरुहे नाभिस्थले वर्तमानो नाभिं मह्यात्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकम् कटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मकोऽवतु वकारादिलकारान्त षट्पत्राम्बुजबोधकः जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु सिद्धासनसमासीन ऊरो सिद्धेश्वरोऽवतु वादिशान्तचतुष्पत्र सरोरुहनिबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रहे पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पात्ववधूतेन्द्र पात्वङ्घ्रितीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जात्मकोऽवतु अस्थिनिस्थिरधिः पायान् मेधां मेधा प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं हृषीकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वेश पातु ज्ञानेन्द्रियाण्यजः बन्धून् बन्धूत्तमः पायाच्छत्रुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवित् पातु पश्वादीन् पातु साङ्गभृत् प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपति पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पात्वाज्ञेयां मखात्मकः यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिहृत् वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कौबेर्यां धनदः पातु पात्वैशान्यां महागुरुः
सिद्धः पात्वधस्ताज्जटाधरः रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः करन्यासः ॐ द्रामङ्गुष्ठाभ्यां नमः ॐ द्रीं तज्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं शिखायै वषट् ॐ द्रैं कवचाय हुम् ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रः अस्त्राय फट् ॐ भूर्भुवः सुवरोमिति दिग्विमोकः एवं शिवेन कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसुतेन पूर्वम् यः कोऽपि वज्रकवचं पठतीह लोके दत्तोपमश्चरति योगिवरश्चिरायुः इति श्रीरुद्रयामले हिमवत्खण्डे उमामहेश्वरसंवादे श्रीदत्तात्रेयवज्रकवचस्तोत्रम् श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आरती साई बाबा सौख्यदातार जीवा चरणारजताली द्यवदासा विसावा भक्ता विसावा आरती साई बाबा। जाळुनिय आनंग सस्वरूपी राहेदंग मुमुक्ष जनदावी निज डोळा श्रीरंग आरती साई बाबा। जयमानी जैसा भाव तय तैसानुभाव दाविसी दया घना ऐसी तुझी ही मावा आरती साई बाबा। तुमचे नामाद्याता हरे संस्कृती व्याधा आगाध तव करणी
ಮಾರ್ಗ ದವಿಸಿ ಅನಾಥ ದವಿಸಿ ಅನಾಥ ಆರತಿ ಸಾಯಿ ಬಾಬಾ. कलियुगी अवतार सद्गुण परब्रह्म साचर अवतीर्ण झूला से स्वामी दत्ता दिगंबर दत्ता दिगंबर आरती साई बाबा. दिवस गुरुवारी भक्त करी तिवारी प्रभु पद पहवाया भव भयानिवारी भयानिवारी आरती साई बाबा. माझ्या निज द्रव्य ठेवा तव चरण सेवा मागणे हेची आता तुम्हा देवादिदेवा देवादिदेवा आरती साई बाबा. दिन चातक निर्मल तोय निज सुख पाजवे माधवाय संभाळ आपुणी बाका आरती साई बाबा. सौख्यदातार जीव चरणार जताळी द्यावदासा विसावा भक्ता विसावा आरती साई बाबा. श्री दक्षिणामूर्ति वर्णमाला स्तोत्रम् ओमित्येतद्यस्य बुधैर्नाम गृहीतं यद्भासेदं भाति समस्तं वियदादि यस्याज्ञातस्वस्वपदस्था विधिमुख्या सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि. नम्राङ्गाणां भक्तिमतां यः पुरुषार्थान् दत्त्वा क्षिप्रं हन्ति च तत्सर्वविपत्तेः. पादाम्भोजाधस्तनितापस्मृतिमीशं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि. मोहध्वस्त्यैवैणिकवैयासिकिमुख्याः संविन्मुद्रा पुस्तकवीणाक्षगुणान्यम् हस्ताम्भोजैर्बिभ्रतमाराधितवन्त सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि. भद्रारूढं भद्रदमाराधयितॄणां भक्ते श्रद्धापूर्वकमीशं प्रणमामि.
श्रितवर्णा भक्ता काले वर्णगृहीत्यै प्रजपन्तः मोदन्ते सम्प्राप्तसमस्तश्रुतितन्त्रा सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मूर्तेश्छाया निश्चितमन्दाकिनीकुन्द प्रालेयाम्भोराशिसुधाभूतिसुरेभा यस्याभ्राभाः सविधौ दक्षशिरोधे सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तप्तस्वर्णच्छायजटाजूटकटाः प्रोद्यद्विजीवल्लिविराजत्सुरसिन्धुं नित्यं सूक्ष्मं नित्यनिरस्ताखिलदोषं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि येन ज्ञातेनैव समस्तं विदितं स्यात् यस्मादन्यद्वस्तु जगत्यां शशशृङ्गं यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मत्तो मारो यस्य ललाटाक्षि भवाग्नि स्फोजत्कीलप्रोषितभस्मीकृतदेहः तद्भस्मासेद्यस्य सुजातपटवास स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि यम्भोरासौ संश्रुतिरूपे लुठतान्त पारं गन्तुं यत्पदभक्ते दृढनौका सर्वाराध्यं सर्वगमानन्दपयोधिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मेधावी स्यादिन्दुवतं संहृतवीणं कर्पूराभं पुस्तकहस्तं कमलाक्षं चित्ते ध्यायन् यस्य वपुध्राग्निमिषाथं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि धाम्नां धामप्रौढरुचीनां परमं यत् सूर्यादीनां यस्य सहेतु जगदादेः एतव्यानो यस्य न सर्वेश्वरमेत्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रत्याहारप्राणनिरोधादिसमर्थै भक्त्यैतान्तैः संयुतचित्तैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरयाय स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि ज्ञांसि भूतान् प्राणिनयेतान् फलदात चित्तान्तस्थः प्रेरयते स्वे सकलेऽपि कृत्ये देव प्राक्तनकर्मानुसरसं स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रज्ञामात्रं प्रापितसंवेन्निजभक्तं प्राणाक्षादे प्रेरयितारं प्रणवार्थं प्राहु
शिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीदक्षिणामूर्तिवर्णमालास्तोत्रम्। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी सनोऽवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणम् सर्वरक्षाकरं वन्दे स्मर्तृगामी सनोऽवतु। शरणागतदीनार्त परित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी सनोऽवतु। सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मर्तृगामी सनोऽवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी सनोऽवतु। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामी सनोऽवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामी सनोऽवतु। जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसपदं वन्दे स्मर्तृगामी सनोऽवतु। जयलाभयशकामा दातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमं प्रपठेत् सुकृती भवेत्।